नमः सभायै सभापतिभ्यश्च तत्र सभाध्यक्षेभ्यः आगतेभ्यः विराजितेभ्यः मम गुरुवर्येभ्यः नमस्कृताञ्जलिं समर्प्य वैदिककर्मसु समजविज्ञानम् इति विषयमधिकृत्य लेखः अमुं यथामति प्रस्तौमि। तत्रादौ कालवन्दना सारं या नगरी महान् स नृपतिस्तामन्तचक्रं च तत् पार्श्वे तस्य च सादग्विदग्धपरिषत् ताश्चन्द्रबिम्बाननाः उद्वृत्तस्य च राजपुत्रनिवहस्ते वन्दिनस्ताः कथाः सर्वं यस्य वशादगात् स्मृतिपथं कालाय तस्मै नमः। उपर्युक्तश्लोके निर्दिष्टं कालपुरुषस्वरूपं वयं सर्वे जानीमः। सोऽयं कालपुरुषः वेदोक्तकर्माश्रितः मानवाभ्युदयार्थं समभीप्सितं यज्ञानं वेदेषु विद्यते ततोऽधिकं नान्यत्र क्वचित्। अत एव सर्वं वेदात् प्रसिद्ध्यति यतः सर्वाः प्रवृत्तयः सर्वं ज्ञानमयो हितः इति वेदार्थकसूचकानि सप्रमाणोदाहरणानि दृश्यन्ते। सर्वं ज्ञानमयो हितः इत्युक्तेन सर्वविधज्ञानानां मूलः वेद एव इति ज्ञायते। तेषु सर्वविधेषु ज्ञानेषु कालज्ञानम् अन्यतमम्। तत्र ऋग्वेदे अस्य वामीयसूक्ते कालज्ञानसूचकः एकः मन्त्रः वर्तते। तस्मिन् संवत्सरसंस्थं कालचक्रस्वरूपं प्रतिपादितम्। तत्र त्रिविधानि संवत्सरकालचक्राणि सूचितानि। प्रथमं चक्रं 12 परिधिरूपकाणां 12 मासानां, द्वितीयचक्रं त्रयाणां नाभिरूपकाणां ग्रीष्मवर्ष हेमन्ताख्यानां ऋतुफलकानां, तृतीयं चक्रं 60-उत्तर-300 दिनानां चेति सूचितम्। तत्र मन्त्रः एवमुक्तः: 12 प्रथयश्चक्रमे कन्द्रेणि नभ्यानिक उतच्चीकेता तस्मिन् साकन्त्रे शतानशङ्कपर्पिता षष्टिर्नचालाचलासाः इति। वयं सर्वे जानीमः एव अस्माकम् आधुनिकजीवने कालस्यास्ति महदुपादेयत्वं। तत्रोक्तमेव सुभाषिते क्षणत्यागे कुतो विद्या इति। न केवलं विद्याक्षेत्रे अपि तु एकैकस्य क्षणस्य सदुपयोगः सर्वेषु क्षेत्रेषु अस्माभिः कर्तव्यो भवति। तत्रापि वैदिककर्मोक्तदिशा क्षणस्य सदुपयोगः क्रियते चेत् दोषः न सम्भवति। अद्यतनमानवैः वेदोक्तकर्माचरणं पुरातनकालत्वेन जीर्ण्यत्वेन वा मन्यते। केचन अनेनाचरणेन केवलं भुक्त्योपादनफलमेव लभ्यते इति वदन्ति, किन्तु तथा नास्ति। एकैकस्य कर्मणः तथ्यात्मकान्वेषणेन वेदोक्तकर्मसु वैज्ञानिकज्ञानमपि दरीदृश्यते। अद्यतन वैदेशिकवैज्ञानिकाः देशीयवैज्ञानिकाश्च समयप्रजानमधिकृत्य च बहुशोधकार्यं कुर्वन्तः सन्ति। किन्तु अस्माकं महर्षिभिः बहुकालात् पूर्वमेव समयप्रजानविषयः तत्तद्विशिष्टस्थानेषु समयभेदश्च स्मृत्यादिग्रन्थेषु वर्तितः। तत्र समयस्य परिज्ञानं विष्णुपुराणादिग्रन्थेषु निमेषादारभ्य युगयुगान्तं बोधितं। मनुस्मृतावपि तथैवोक्तम्। तत्र मनुना विशेषेण समयभेदः स्थानमनुसृत्य चतुर्धा कृतः। तानि च 4 स्थानानि भूलोक, पितृलोक, देवलोक, ब्रह्मलोकश्चेति। तत्र वैदिकनित्यकर्मसु पञ्चमहायज्ञानाम् आचरणं प्रतिदिनं कर्तव्यं भवति। ते च यज्ञाः देवपितृमनुष्यभूतब्रह्मणाम् इति 5 भवन्ति। तत्रोक्तं गौतमधर्मसूत्रे पञ्चानां यज्ञानामनुष्ठानं देवपितृमनुष्यभूतब्रह्मणाम् इति। एतेषां देवपितरादिविभागानां स्थानानुगुणं कालभेदः मनुस्मृतौ दृश्यते। तत्रादौ मनुना भूतमनुष्ययोः समयपरिमाणं साम्यत्वेन प्रतिपादितम्। अवशिष्टानां देवपितृब्रह्मणां समयपरिमाणं भेदेन सूचितम्। आदौ मानवानाम् अहोरात्रकालक्रमः निमेषादारभ्य मुहूर्तान्तं प्रतिपादितः। ततो देवानां मानवानां च अहोरात्रविभजनकर्ता सूर्यः इति उपदिष्टम्। पितराणाम् अहोरात्रविभजनकर्ता कृष्णशुक्लपक्षत्वेन चन्द्रः इति सूचितम्। एवञ्च मानवानाम् अहोरात्रपरिमाणं 30 मुहूर्तिकं प्रोक्तम्। पितराणाम् अहोरात्रपरिमाणं मासिकमित्युक्तम्। देवानाम् अहोरात्रपरिमाणम् उत्तरायणदक्षिणायत्वेन वार्षिकमिति सूचितम्। तथा च प्रमाणानि निमेषादशताष्टौ च काष्ठास्त्रिंशत्तुताः कलाः 30 कलामुहूर्तस्यादहोरात्रं तु वामतः अहोरात्रे विभजते सूर्यो मानुषदैविके
रात्रिस्वप्नाय भूतानां चेष्टायै कर्मणामः पित्रे रात्र्यः निमासः प्रविभागस्तु पक्षयोः कर्मचेष्टा स्वः कृष्णशुक्लस्वप्नाय सर्वरि दैवे रात्र्यः निवर्षं प्रविभागस्तयोः पुनः अहस्तत्रोदगजनं रात्रिश्च दक्षिणाजनम् इति। अनेन प्रकारेण देवपितृमनुष्याणां दिनपरिमाणम् उक्तं। ततो ब्रह्मणः दिनपरिमाणं सूचितं। ब्रह्मणस्य दिनपरिमाणज्ञाने युगानां कालज्ञानम् आवश्यकं भवति। तथैव प्रतियुगेषु कति वर्षसङ्ख्या भवति इत्यपि ज्ञातव्यं भवति। यत्र मानवानां 60-300 वर्षाणि भवन्ति तत्र देवानाम् एकवर्षस्य परिमाणम् उक्तं। ततश्च 4 3 2 1 च क्रमशः सहस्राख्याः वर्षसङ्ख्याः कृत त्रेता द्वापार कलियुगेषु भवन्ति इति स्मर्तव्यम्। एवमेव 4 3 2 1 च क्रमशः शताख्याः वर्षसङ्ख्याः युगारम्भे युगान्ते च सन्ध्यासन्ध्यांशत्वेन योजनीयाः इत्युक्तम्। तत्र 4सहस्रदैववर्षाणां कृतयुगस्य मानं सूचितम्। एवञ्च युगारम्भे युगान्ते च 400 अतिरिक्तेन योजयेत् इत्यपि चोक्तम्। तदाहत्य दैववर्षसङ्ख्या 800-400 भवति। मानुषवर्षपरिमाणेन तु 28,17,17,00,000 कृतयुगं भवति। तथैव इतरेषां युगानां मानुषवर्षगणना दैववर्षसङ्ख्यायाः 60-300 गुणितेन कालेन कर्तव्या। तत्र चतुर्षु युगेषु मानुषवर्षसङ्ख्या विंशतिसहस्रोत्तर 43 भवति। दैववर्षसङ्ख्या 12,000 च भवति। 12,000 वर्षाणाम् एकं दैवयुगं सूचितम्। एतादृशानां सहस्राणां दैवयुगानां ब्रह्मणः एकदिनं, सहस्राणां दैवयुगानां ब्रह्मणः एकरात्रिश्च भवति। तथैव 2,000 दैवयुगानां ब्रह्मणः अहोरात्रं भवति। तत्र 2,000 दैवयुगेषु 12,000 दैववर्षसङ्ख्यायाः 2,000 दैवयुगैः गुणितेन 40,00,000 दैववर्षाणि भवन्ति। सहस्रचतुर्युगेषु तावतामेव वर्षाणां 60-300 गुणितेन 64,000,000 भवति। एतावतां मानुषवर्षाणां ब्रह्मणः अहोरात्रं स्मर्यते। तत्रोक्तं 4,000 वर्षाणां तु कृतयुगं तस्य तावच्छति सन्ध्यांशश्च तथाविधिः इतरेषु ससन्ध्येषु ससन्ध्यांशेषु च 3 एका भाजेन वर्तन्ते सहस्राणि शतानि च यदेतत्परिसङ्ख्यातमादावेव चतुर्युगम् एतद्वारसदाहस्रं दैवानां युगमुच्यते दैविकानां युगानां तु सहस्रं परिसङ्ख्यया ब्राह्ममेकं हर्त्येयं तावती रात्रमेव च इति। एवं प्रकारेण मानुषदैवभेदेन युगानां कालः उक्तः। एवञ्च ब्रह्मणः एकदिने कति दैवयुगानि कति चतुर्युगानि भवन्ति इति उक्तं। तथैव कति दैववर्षाणि कति मानुषवर्षाणि भवन्ति इत्यपि मनुस्मृतौ सूचितम्। ब्रह्मणः आयुमनुसृत्य कालविवरणं। तत्र विष्णुपुराणे पराशरमहर्षिणा ब्रह्मणः मानेन ब्रह्मणः आयुः वर्षशतमिति सूचितं। तथा चोक्तं निजेन तस्य मानेन आयुर्वर्षशतं स्मृतं तत्पराख्यं तदर्थं च परार्थमभिधीयते। ततो मन्वन्तरपरिमाणं सूचितं। तत्र 14 मन्वन्तराणि प्रोक्तानि। प्रत्येकेषु मन्वन्तरेषु 1,70 चतुर्युगानि 1,70 दैवयुगानि वा वर्तन्ते। तत्र 1,70 दैवयुगानां 14 संख्याभिः गुणितेन दैवयुगसङ्ख्या 94,900 इति लभ्यते। वस्तुतः ब्रह्मणः एकदिनं सहस्रदैवयुगानां भवति। अतः अवशिष्टानां षण्णां दैवयुगानां 14 मन्वन्तरेषु विभाजितेन 3,50 दैववर्षसङ्ख्या भवति। सा संख्या प्रतिमन्वन्तरेषु योजनीयाः इति। तदानीं या संख्या प्राप्यते सा 3,170,000 इति। सा दैववर्षसङ्ख्या प्रतिमन्वन्तरे भवति। तथैव मानुषवर्षसङ्ख्या 80,750,000,85 कोटि इति भवति। उपर्युक्तस्य एकमन्वन्तरकालस्य 14 गुणः कालः ब्रह्मणः एकदिनत्वेन भवति। अर्थात् सहस्रदैवयुगानां सहस्रचतुर्युगानां यः कालः सः विज्ञेयः इति। तस्य दिनस्य अनन्तरं नैमित्तिकनाम्नः ब्राह्मप्रलयः भवति। प्रलयानन्तरं भूर्भुवस्वरलोकाः ज्वलन्ति। तेन कारणेन महर्लोकस्य सिद्धगणाः लोकपरिवर्तनं कुर्वन् जनलोके गमिष्यन्ति। एवं त्रिलोकानि जायमानानि जलमयानि जायमानानि सन्ति इति दृष्ट्वा जनलोकनिवासिनः ध्यानादिकं कुर्वन् नारायणरूपी कमलयोनि ब्रह्मणः भक्तिं कुर्वन्ति। ततो ब्रह्मा त्रिलोकस्थग्रासैः सन्तृप्य तस्य परिमाणस्य रात्रिसमये शेषरजोपरि शयनं करोति। रात्रिसमाप्त्यनन्तरं पुनः सृष्टेः संरचनां करोति। मानुषदैववद् ब्रह्मणः परिमाणेन पक्षमास संवत्सरक्रमेण एकवर्षं भवति। एवं शतवर्षमेव ब्रह्मणः परमायुः भवति इति सूचितम्। अधुना ब्रह्मणः एकपरार्धम् एतावत्पर्यन्तं व्यतीतम्।
परार्धान्तस्य पाद्मनामक महाकल्पमपि व्यतीतम्। इदानीं तु द्वितीयपरार्धं प्रचलन् अस्ति। तत्रापि द्वितीयपरार्धस्य वाराहनामकं प्रथमकल्पं जायमानम् अस्ति। तत्र प्रमाणं चतुर्युगाणां संख्याता साधिका ह्येकसप्ततिः मन्वन्तरं मनोः कालः सुरादीनां च सप्तमा अष्टौ शतसहस्राणि दिव्यजा संख्यजा स्मृतं द्विपञ्चाशत् तथान्यानि सहस्राण्यधिकारतो त्रिंशत्कोट्यस्तु सम्पूर्णा संख्याता संख्यजा द्विजा सप्तषष्टिस्तथान्यानि निजुतानि महामने विंशतिस्तु सहस्राणि कालोऽयमधिकं विना मन्वन्तरस्य संख्येयं मानुषैर्वत्सरैर्द्विजा चतुर्दशगुणो ह्येष कालो ब्राह्ममः स्मृतं ब्राह्मो नैमित्तिको नामो तस्यान्ते प्रतिसञ्चरः तदा हि दक्ष्यते सर्वं त्रैलोक्यं भूर्भुवादिकं जडं प्रजान्तिता वार्ता भारतलोकदिवाचरः एकार्डवेदु त्रैलोक्य ब्रह्मानारायणात्मकः भोगिश्रीजां गतश्येते त्रैलोक्यग्रासबृंहितः जनस्थैर्योगिभिर्दे देवश्चिन्त्यमानोऽब्जसम्भवः तत्प्रमाणां हितां रात्रिं तदन्ते सृजदेवतः एवं तु ब्रह्मणो वर्षमेवं वर्षशतं च जत शतं हितस्य वर्षाणां परमाजुर्महात्मनः एकमस्युब्जतीतं तु परार्थं ब्रह्मणो नथ तस्यान्ते भून्महाकल्पः पाद्मैत्यभिविश्रुतः द्वितीयस्य परार्धस्य वर्तमानस्य वैद्युता बाराह इति कल्पोऽयं प्रथमः परिकीर्तितः इति। अनेन प्रकारेण पूर्वतनसमयव्यवस्था अद्यतनसमयव्यवस्था च विष्णुपुराणे सूचिता। अनेन परिज्ञानेन कालज्ञानं लोकज्ञानं च अवाप्तुं शक्यते। अद्यतनवैज्ञानिकैः काललोकविषयोः नाम परिवर्तनं टाइम एवं स्पेस इत्यनेन कृतमस्ति। स एव विषयः अस्माभिः मुनिभिः बहुकालात् आदौ एव सूचितः। तत्र बहुभिः वैज्ञानिकैः अन्तरिक्षमध्ये गमन आगमनवेलायां निमेषात्मकः समयभेदः प्रमाणीकृतः वर्तते, किन्तु एतावत्पर्यन्तं तैः आत्यन्तिकी उपलब्धिः न प्राप्ता। तत्र आल्बर्ट् ऐन्स्टैन् इत्येकः जर्मन् देशीयः वैज्ञानिकः आसीत्। तेन समयप्रजानमवलम्ब्य द्वित्रादि अनुमानानि शोधितानि। तेषु गुरुत्वाकर्षणशक्तिमवलम्ब्य अनुमानम् अन्यतमम्। यत्र गुरुत्वाकर्षणप्राबल्यं भवति तत्र समयवाहः गुरुत्वाकर्षणरहितक्षेत्रापेक्षया मन्देन भवति इति ज्ञापितम्। वैज्ञानिकाः ब्लैक् होल् इति एकं विषयं शोधितवन्तः। तस्मादेव सृष्टिप्रपञ्चस्य विस्तारः इत्यङ्गीकृतवन्तः। वैदिकधर्मानुजायिनस्तु ब्रह्मा एव संसारस्य सृष्टिकर्ता इति अङ्गीकुर्वन्ति। तत्र सन्दर्भेऽस्मिन् भागवतपुराणे तकुत्मीराज्ञः ब्रह्मलोकगमनमधिकृत्य काचित् कथा दृश्यते। सा च एवम्। एकः ककुत्मीराजा आसीत्। सः स्वस्य रेवती नामककन्यायाः विवाहे वरं परिप्रष्टुं ब्रह्मलोके गतवान्। तत्र ब्रह्मा गन्धर्वसङ्गीतश्रवणे व्यस्तः आसीत्। तत्कारणात् किञ्चित् कालं प्रतीक्षां कृत्वा ब्रह्माणं स्वमतं श्रावितवान्। तदानीं ब्रह्मा तं प्रति प्रहस्य उक्तवान्, हे राजन्, तव आगमनवेलायामेव भवतः परिमाणस्य 27 दैवयुगानि व्यतीतानि। भवतां सगोत्रिणः सुहृज्जनाः साम्राज्यं सर्वमपि समाप्तं जातमस्ति। भवान् यदालोच्यात् अत्रागतवान् आसीत् तदनुसारं तु वरस्य त्यजनं मया कर्तुं न शक्यते। तथापि इदानीन्तनकालीयः कश्चन वरः तव कन्यायाः विवाहार्थं योग्यः अस्ति इति उक्त्वा बलरामस्य नाम सूचितवान्। ब्रह्मणः तद्वचनं श्रुत्वा स्वराज्ये आगतवान्। तत्र सत्यमेव ब्रह्मावचनवत् युगानि व्यतीतानि आसन्। ततः ब्रह्मणोक्तप्रकारेण कन्यकायाः विवाहं बलरामेण सह कारितवान्। तत्रेदं प्रमाणम्। तस्य पुत्रशतं जज्ञे ककुद्मिज्येष्ठमुत्तमं ककुद्मीरेपतीं कन्यां स्वाम् आदाय विभुङ्गतः पुत्र्या वरं परिप्रष्टुं ब्रह्मलोकम् अपावृतम् आवर्तमाने गान्धर्वे स्थितो लब्धः क्षणाक्षणं तरन्त आद्यमानस्य स्वाभिप्रायं जवेदजत। तत्श्रुत्वा भगवान् ब्रह्मा प्रहस्य तमुवाचः, अहो राजन्यरुद्धास्ते कालेन हृदये कृताः तत्पुत्रपौत्रनप्तॄणां गोत्राणि च न शृण्महे। कालोऽभिजातस्तृणव चतुर्युगविकल्पितः तद्गच्छ देवदेवांशो बलदेवो महापतः। कन्यारत्नमिदं राजन्नरत्नाय देहि भोः भुवो भारावताराय भगवान् भूतभावतः अवतीर्णादिरांशेन पुण्यश्रवणकीर्तनः इत्यादिष्टोऽभिवान् व्याजं नृपस्वपुरमागतः त्यक्तुं पुण्यजनत्रादात् भ्रातृभिर्दिक्षवस्थितैः सुतां दत्त्वानवद्याङ्गिं बलाय बलचारिणे बदर्जाख्यं गतो राजा तप्तुं नारायणाश्रयम् इति। अनेन ज्ञायते यत् पुराणादिग्रन्थेषु न केवलं काल्पनिककथा उपदिष्टा वर्तते, अपि तु अस्माकं ज्ञानवर्धकाः विशिष्टवैज्ञानिकाश्च तत्र वैज्ञानिकांशाश्च तत्र बोधिताः। अत्र वैदेशिकवैज्ञानिकानामपि मतमतान्तरम् आसीत्। न्यूटन् इति वैज्ञानिकेन कालप्रजालं न सम्भवति इति सूचितवान् आसीत्। तावत्पर्यन्तम् उपर्युक्तकथासन्दर्भः काल्पनिककथारूपेण मन्यते स्म।
कालान्तरेण 200 वर्षात् परं यदा ऐन्स्टैन् इति वैज्ञानिकेन कालभेदः कालप्रजानं च भवितुमर्हति इति शोधितं तदानीं सा एव काल्पनिककथा सत्यकथात्वेन परिवर्तिता। एवमेव प्रतिकथासु द्रष्टुं शक्यते। तत्र अस्माकं जननमरणचक्रे समयचक्रस्य विभागत्रयं वर्तते। प्रथमः भूर्लोके जननादिमृत्युपर्यन्तं, द्वितीयः मृत्योपरान्त आत्मनः परलोकप्राप्तिपर्यन्तं, तृतीयः परलोके फलानि कष्टानि वा भुक्त्वा पुनर्जन्मार्थं समयचक्रप्रवेशः इति। तत्र जन्मनः परं मृत्युः यथा निश्चितः तथैव मृत्योः परं जननमपि निश्चितम्। अतः सर्वेपि एनां प्रक्रियां जन्ममृत्युबन्धननाम्ना व्यवहरन्ति। तस्मात् जन्ममृत्युबन्धनात् कालबन्धनात् वा विमुक्त्यर्थं यत्नः कर्तव्यः। तत्र ब्रह्मलोकगमने एव कालबन्धनात् रक्षणं भवति इति हेतोः ब्रह्मलोकप्राप्त्यर्थं यानि संस्कारकर्माणि कर्तव्यानि भवन्ति तानि आचरितव्यानि। तत्र जन्मनः परं प्रप्रथमसंस्कारः जातसंस्कारः भवति। तस्मिन् संस्कारे शिशोः परिधानं कालानुगुणं सूचितं। तत्र क्रमः अहरादिसंवत्सरकालपर्यन्तं भवति। तत्र कर्म इदं शिशोः कालप्रवेशरूपेणापि वक्तुं शक्यते। तस्य समयक्रमः एवमुक्तः: अहः रात्रिः, अहोरात्रम्, अर्धमासः, षण्मासाः, ऋतवः, संवत्सरम् इति। तत्र प्रमाणम्: अथैनं परिगदात्यह्ने त्वा परिगदाम्यहस्त्वा रात्रे परिगदातु रात्रिस्वाहोरात्राभ्यां परिगदात् अहोरात्रो त्वार्धमासेभ्यः परिदत्ता वर्धमासात् त्वामासेभ्यः परिददतु मासास्त्वऋतुभ्यः परिददत् ऋतवस्त्वा संवत्सराय परिददतु इति। कालः एकः गमनमार्गः। अतः मृत्योः अनन्तरम् आत्मनः गमनमपि समयेन भवति इति छान्दोग्योपनिषदि प्रोक्तम्। तत्र समयक्रमः पूर्वोक्तपञ्चमहायज्ञप्रकारेण देवपितृमनुष्यब्रह्मणां दिनपरिमाणेन द्विधा दृश्यते। एकः अहरादिसंवत्सरान्तम्, अपरः रात्र्यादिदक्षिणायनपर्यन्तम् इति। तत्र प्रथमः समयक्रमः ब्रह्मलोकप्राप्तये एवमुक्तः: अहः शुक्लपक्षम्, उत्तरायणं, संवत्सरम् इति। ततः आदित्यं चन्द्रमसं विद्युतं ब्रह्मलोकं चेति। तत्र प्रमाणम्: अहरन्ध आपूर्यमाणपक्षमापूर्यमाणपक्षाद्यान् षडुदङ्गेति मासांस्तान् मासेभ्यः संवत्सरं संवत्सरादादित्यमादित्यात् चन्द्रमसं चन्द्रमसा विद्युतं तत्पुरुषो मानवः स एनान् ब्रह्मगमयत्येष देवयानः पन्था इति। द्वितीयः पितृलोकगमनमार्गस्य समयक्रमः उक्तः। स च रात्रिः, कृष्णपक्षं, दक्षिणायनम् इति। ततश्च नैते संवत्सरमपि प्राप्नुवन्ति इति सूचितम्। अतः मासेभ्यः पितृलोकमिति गमनं विशेषेण सूचितम्। तत्र चोक्तं: रात्रिं रात्रेरपरपक्षमपरपक्षाद्यान् षड्दक्षिणैति मासांस्तान् नैते संवत्सरमपि प्राप्नुवन्ति मासेभ्यः पितृलोकम् इति। तृतीयः पुनर्जन्ममार्गस्य समयक्रमः प्रोक्तः। स च आगमनमार्गः पितृलोकगमनमार्गवदेव भवति। तदुक्तं: तस्मिन् यावत् सम्पातमुषित्वाथैतमेवाध्यानं पुनर्निवर्तन्ते इति। यावत्पर्यन्तं परलोके उपभोक्तनिमित्तकस्य कर्मणः क्षयः न भवेत् तावत्पर्यन्तं तत्र स्थित्वा पुनर्निवर्तन्ते। तल्लोकात् भूलोकप्राप्तिः इत्यर्थः। तत्र सन्देहः यदि सर्वेषामपि पापकर्मणां पुण्यकर्मणां वा उपभोगः परलोके भोक्तश्चापि पुनः पुनर्जन्म किमर्थमिति। तत्र समाधानं भाष्ये एवमुक्तम्: मनुष्यलोके शरीरोपभोगनिमित्तानि कर्माणि अनेकानि सम्भवन्ति, न च तेषां चन्द्रमण्डल उपभोगः, अतः अक्षीणानि तानि। तत्र प्रथममार्गस्य नाम देवयानपन्था इति सूचितम्। अतः देवानां यत्र दैनिकी शक्तिः भवति तदा एव देवयानस्य मार्गः गमनयोग्यः भवति। उदाहरणार्थं पूर्वोक्तप्रकारेण मानुषदैवजनस्य मुख्यकारणं सूर्यः अस्ति इति कारणात् अहः गमनयोग्यः भवति। तथैव शुक्लपक्षः पितराणां रात्रिसूचकः, अतः शुक्लपक्षोऽपि दैवशक्तित्वेन मन्तव्यः। उत्तरायणसमयः देवतानां दिनत्वेन अस्ति इत्यतः गमनयोग्यः मन्तव्यः। संवत्सरं देवतानाम् अहोरात्रत्वात् तत्रापि देवाः नेतुं शक्ताः भवन्ति। अतः देवयानस्य ब्रह्मलोकगमनम् अविरोधेन भवति इति स्मर्तव्यम्। किन्तु द्वितीयमार्गः पितृलोकगमनमार्गः। तत्र पूर्वोक्तप्रकारेण मानुषदैवदिनस्य विभजनकर्ता सूर्यः अस्ति इति हेतोः रात्रौ पितृलोकगमनं सम्भवति। ततः कृष्णपक्षे पितराणां दैनिकी शक्ति अस्तीति भावात् पितृलोकगमनं सम्भवति। एवमेव दक्षिणायनं देवानां रात्रिः, तस्मात् देवयानस्य मार्गः नोपलभ्यते, पितृलोकगमनस्यैव लभ्यते इति ज्ञातव्यम्। अतः एव देवयानमार्गप्राप्त्यर्थं मनुष्यः रात्रौ मृते अपि दिने एव तस्य अन्तिमसंस्कारं कुर्वन्ति। तत्र पक्ष अयनपर्यन्तं संस्काररहितं प्रेतं स्थापितुं न शक्यते इति हेतोः कृष्णपक्षे दक्षिणायने एव अन्तिमसंस्कारं कुर्वन्ति।
किन्तु महाभारते भीष्मपितामहानां सकाशे इच्छामरणशक्तेः वरदानं प्राप्तमासीत् इति हेतोः उत्तरायणे स्वस्य प्राणत्यक्तुं शक्तवन्तः इति। तृतीयमार्गः पुनर्जन्ममार्गः। तत्र मार्गस्तु पितृलोकगमनमार्गः एव पुनः आगमने भवति। यद्यपि तत्र मार्गः समानः निर्दिष्टः, किन्तु समयपरिमाणभेदः तत्र दृश्यते। यत् पुनः आगमनसमयः पितराणां दिनपरिमाणेन अथवा मानवानां परिमाणेन मन्तव्यः इति प्रश्नः उद्भवति। तत्र पितराणामेव समयपरिमाणं भवितुमर्हति इति वक्तुं शक्यते। यतः स्थानमनुसृत्यैव कालः प्रोक्तत्वात् देवलोकात् पुनः आगमने सांवत्सरिकस्य दिनपरिमाणं, पितृलोकात् पुनः आगमने मासिकस्य दिनपरिमाणं स्यादिति। एतादृशम् अस्माकं वैदिककर्मविज्ञानं युगयुगेभ्यः प्रचार्यमानमस्ति इति भीष्माचार्यस्य उदाहरणेन स्मर्तव्यम्। प्राचीनाः उपासकाः स्वश्रद्धां कर्मणि संस्थाप्य तत्तत्कर्माणि आचरितवन्तः। तत्र न केवलं कर्मणाम् आचरणं पूर्वाचारैः सश्रद्धया कृतम्, अपि तु तेषां कर्मणां संरक्षणदायित्वं यथा मानववंशोपकाराय युगयुगान्तं भवेत् तथा परिपालितम्। तेषाम् एतादृशोपकारार्थं वयं सर्वे सदा सर्वदा ऋणी भवामः। तैः निर्दिष्टमार्गे सङ्गच्छामः इत्युक्त्वा विरमामि इति शम्।